ॐ दुर्गादेवे नमः दुर्गास्तोत्रं कत्यायनीमहामाये खड्गबाणधनुर्धरे खड्गधारिणीचञ्चडी दुर्गादेवी नमोस्तुते वसुदेवसुते काली वासुदेवसहोदरी वसुन्धराश्रिये नन्दे दुर्गादेवी नमोस्तु ते योगनिद्रे महानेद्रे योगमाये महेश्वरी योगसिद्धिकरिशुद्धे दुर्गादेवी नमोस्तु ते शङ्खचक्र गदापाणे शार्गजायतबाहवे पीताम्बरधरे धन्ये दुर्गादेवी नमोऽस्तु ते ऋग्यजुस्सामथर्वाणश्चतुस्सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्राह्मी दुर्गादेवी नमोस्तु ते वृष्णीनां कुलसम्भुते विष्णुनाथसहोदरी वृष्णिरूपधरे धन्ये दुर्गादेवी नमोऽस्तु ते सर्वज्ञे सर्वज्ञेशत्वे सर्वे शे सर्वसाक्षिणी सर्वामृतजटाभारे दुर्गादेवी नमोस्तु ते बावु महासत्वे अष्टमी नवमी प्रिये अट्टहासप्रिये भद्रे दुर्गादेवी नमोऽस्तुते दुर्गाष्टकमिदं पुण्यं भक्तितोयपठे नरः सर्वकाममवाप्नोति दुर्गालोकं स गच्छति